शिव ध्यान ध्यायेन्नित्यम् महेशम् रजतगिरिनिभम् चारुचन्द्रावतंसम् रत्नकल्पोज्ज्वलाङ्गम् परशुवरमृगाभीतिहस्तम् प्रसन्नम् पद्मासीनम् समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिम् वसानम् विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदारमन्तं हृदयारविन्दे भवं भवानी सहितं नमामि वन्दे महेशम् सुरसिद्धसेवितम् देवाङ्गणागीतसुनृत्यतुष्टम् पर्यङ्कघम् शैलसुतासमेतम् कल्पद्रुमारण्यगतम् प्रसन्नम् कैलासे कमनीयरत्नखचिते कल्पद्रुमूले स्थितम् कर्पूरस्फटिकेन्दुसुन्दरतनुम् कात्यायनी सेवितम् गङ्गोत्तुङ्गतरङ्गरञ्जितजटाभारम् कृपासागरम् कण्ठालङ्कृतशेषभूषणमहम् मृत्युञ्जयम् भावये शान्तम् पद्मासनस्तम् शशिधरमकुटम् पञ्चवक्त्रम् त्रिनेत्रम् शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तं नागं पाशं च घण्टाम् प्रलयहुतवहम् साङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि वन्दे शम्भूमापतिं सुरगुरुं वन्दे जगत्कारणम् वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिम् वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियम् वन्दे भक्तजनाश्रयं च वन्दे शिवं शङ्करम् ओ घोरेभ्योऽथ घोरेभ्यो घोरघोरत्तरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्माशिवो मे अस्तु शिवो नमः पार्वतीपतये हर हर महादेव शम्भो शङ्कर